श्री भगवान पांडुरंग परमात्मा, श्री ज्ञानोबराय, जगद्गुरु तुकाराम महाराज, शांति ब्रह्म एकनाथ महाराज, आदि गुरु श्री शंकराचार्य इत्यादि सर्वेषां सतां कृपया प्रचलितः अयं पाठः। अत्र ब्रह्मसूत्रस्य तृतीयपादस्य 30 अधिकरणस्य विचारः प्रचलन् आसीत्। अत्र सन्देहः अभवत्, आत्मा देहः अस्ति अथवा तस्मात् भिन्नः वर्तते। पूर्वपक्षः वदति आत्मा देह एव, तदर्थम् एकात्मनः शरीरे भावात् इति सूत्रस्य सः प्रयोगम् अकरोत्। इदानीं सिद्धान्ती उत्तरं यच्छति। तदर्थम् एतद् द्वितीयसूत्रं सिद्धान्तसूत्रं पश्यन्तु। एवं प्राप्ते ब्रूमः, एवं पूर्वपक्षे प्राप्ते वयं सिद्धान्तिनः ब्रूमः। किं ब्रूमः? तदुक्तं व्यतिरेकस्तद्भावा भावित्वान् न तूपलब्धिवत्। व्यतिरेकस्तद्भावा भावित्वान् न तूपलब्धिवत्। व्यतिरेकस्तद्भावा भावित्वान् न तूपलब्धिवत्। न तु एतद् व्यतिरेकस् तद्भावा भावित्वात्। पश्यन्तु, अयम् अस्य आत्मनः व्यतिरेकः अस्ति, अर्थात् अयम् आत्मा देहात् भिन्नः वर्तते। व्यतिरेकः इदानीं तु देहात् भिन्नः अस्ति। कस्मात्? तद्भावा भावित्वात्। तस्य शरीरस्य, पश्यन्तु, तस्य शरीरस्य मरणसमये वर्तमानत्वेपि ज्ञानरूपात्मधर्मत्वस्य अस्तित्वात् तद्भावा अभावित्वात्। और देहस्य सत्त्वेपि आत्मना अभावात्। यतोहि देहः अस्ति चेत् तस्य चैतन्यस्य सर्वदा उपलब्धिर्भवेत्। देहे सत्त्वेपि चैतन्यस्य उपलब्धिर्न भवति, अर्थात् देहः आत्मा नास्ति। न तो उपलब्धिवत्। उपलब्धिवत् यदा भूतानां या उपलब्धिः यज्ञानं तेषां भूतानां धर्मः वर्तते, ततः पृथक् अस्ति इति ज्ञायते। तद्वत् भौतिकदेहादीनां यत् ज्ञानं तज्ज्ञानं तस्मात् क्रियात् भिन्नमस्ति इति वक्तव्यम्। न तु एतदस्ति यदुक्तम् अव्यतिरिको देहादात्मनः इति।
यदुक्तम देहाद आत्मनः अव्यतिरेकः एतत् नास्ति। देहाद आत्मनः अव्यतिरेकः देहाद आत्मा अभिन्नः इति यत् पूर्वपक्षिणा उक्तम् एतद् योग्यं नास्ति इति सिद्धान्तिनः प्रतिज्ञा। तत्र सिद्धान्ते उत्तरं ददाति व्यतिरेक एवास्य देहाद् भवितुमर्हति। देहाद् व्यतिरेक देहाद् भेदः एव अस्य आत्मनः भवितुम् अर्हति। कस्मात् देहाद् भिन्न एव आत्मा भवितुमर्हति इति संदेहे लिखितम्। तद्भावा अभावित्वात् तस्य देहस्य भावत्वेपि अस्य आत्मनः अभावात् अयं देहः अचेतनः भवति। तस्मात् न देहः आत्मा। यदि देह भावे भावात् देह धर्मत्वम् आत्मधर्माणां मन्येत। यदि देह भावे भावात् देह का अस्तित्व होने पर देह धर्मत्व आत्मधर्माणाम मन्येत। देह का अस्तित्व होने पर होने से आत्मा के धर्मों को देह का धर्म मानेंगे तो देह भावे अपि अभावात् देह से अस्तित्व अस्ति किंतु आत्मधर्माः तत्र न सन्ति। तस्मात् तद्धर्मत्वम् एतेषां है ना एतेषां धर्माणाम् एवेषां धर्माणाम् आत्मधर्मत्वमपि नास्ति है ना। किम न मन्येत इदं न स्वीकारयेत इदं किं न मन्येत अर्थात् मंतव्यम् आत्मधर्मः एते न सन्ति इति अपि देह धर्म वैलक्षण्यात् देहस्य धर्मस्य भेदात् ये हि देह धर्माः रूपादयः ते यावद्देहं भवन्ति। ये रूपादयः देहस्य धर्माः सन्ति ते सर्वे यावद्देहं भवन्ति। यावद्देहः वर्तते तावदेते अपि धर्माः भवन्ति। प्राणचेष्टादयस्तु सत्यविदेहे मृतावस्थायां न भवन्ति। प्राणस्य चेष्टादयः ये सर्वः ते मृतावस्थायां देहे सत्यपि देहस्य विद्यमानत्वेपि न भवन्ति। देहधर्माश्च रूपादयः परैरपि उपलभ्यन्ते। ये देहस्य धर्माः रूपादयः ते परैरपि अन्यैरपि उपलभ्यन्ते ज्ञायन्ते। न तो आत्मधर्मः चैतन्यस्मृत्यादयः चैतन्यस्मृत्यादयः ये आत्मनः धर्माः सन्ति ते अन्यैः न उपलभ्यन्ते। अपि च सति तावद्देहे सति अपि जीवदवस्थायां येषां भावः शक्यते निश्चेतुं देह सत्यपि जीवदशायां जीवदवस्थायां येषाम् अस्तित्वं निश्चेतुं तावद्देहे सत्यपि जीवदवस्थायां येषां भावः निश्चेतुं न शक्यते। नहीं निश्चेतुं शक्यते निश्चय किया जा सकता है परंतु न तो असत्य अभाव है ना न तो
असती अभाव, इनका अभाव होने पर, क्यों अथवा देही असती अभाव निश्चित न शक्य, देह न होने पर इनका आत्मा के धर्मों का अभाव हम निश्चित नहीं कर सकते, है ना। देह होने पर भी इनका भाव तो हम मान सकते हैं, कोई समस्या नहीं, लेकिन देह का अभाव होने पर आप बोले उसका अभाव मानो, तो ऐसा नहीं है। उस आत्मा के धर्मों का अस्तित्व हो सकता है। अर्थात क्या होता है, यदि देह होने पर है और देह न होने पर नहीं है तो देह के धर्म हो जाते, इसलिए देह न होने पर भी धर्म रहते हैं, इसलिए देह के धर्म नहीं है। पतितेपि कदाचित् अस्मिन् देहे देहांतर संचारेण आत्मधर्म अर्थो अनुवर्तेरन्, अस्मिन् कदाचित् अस्मिन् देहे पतितेपि, अयं देह कदाचित् पतितः तर्हि अपि देहांतर संचारेण अन्य देहेन, है ना, देहांतरे संचारेण अन्यस्मिन् देहे संचारस्य विद्यमानत्वात्, संचार होने से आत्मधर्म अनुवर्तेरन्, आत्म आत्म धर्म अनुवर्तेयो अनुवर्तेयो अनुवर्तरन् अनुवर्तरन् अवर्तनं भवेयुः, ते धर्मः अनुवर्तन्ति इत्यर्थः। यस्य भूतेस्य भूतस्य यस्य अच्छा संशय मात्रेणापि परपक्षः प्रतिषिध्यते, केवल संशय से भी, केवल संशयेनापि परस्य परपक्षस्य लोकायतिकस्य पक्षस्य निषेधः भवति। किमात्मकं न च पुनरिदं चैतन्यं मन्यते, किम स्वरूपम इदं चैतन्यं मन्यते, यस्य भूतेभ्य उत्पत्तिम् इच्छति परः पर्यनो योक्तव्यः, यस्य भूतेभ्य उत्पत्ति उत्पत्ति मनुष्य इच्छति सः परः पर्यनो योक्तव्यः। इस प्रकार दूसरों को, जो पूर्व पक्षी है उसको ये परितः अनुयोक्तव्य, उसको इस विचार में लगाना चाहिए। यह अर्थ तो हम बोल रहे हैं, लेकिन और कुछ हो सकेगा कि देखना पड़ेगा। तो देखिए पहले आगे, नहीं भूत चतुष्टय व्यतिरेकेण लोकायतिकः किंचित तत्वं प्रत्येति ही, क्योंकि यस्मात् भूत चतुष्टय व्यतिरेकेण भूत चतुष्टयाद् भिन्नत्वेन लोकायतिकः, लोकायतिकः माने चार्वाकः किंचित तत्वं न जानाति, भूतों से भिन्न, भूतेभ्यः भिन्नं लोका चार्वाकः अन्य तत्वं न जानाति इति सिद्धान्ति यावत्। तथा पूर्वपक्षी पुनः शंकते, यद अनुभवनं भूतभौतिकानां तच्चैतन्यम् इति चेत्, भूतभौतिकानां यद अनुभवनं, भूतभौतिकानां यद् ज्ञानं तदेव चैतन्यमस्ति इति यदि पूर्वपक्षी वदेत तर्हि वदन्ति तर्हि विषयत्वात् तेषां न तद्धर्मत्वम् अश्नुवीत, तेषां भूतभौतिकानां विषयत्वात्, है ना, न तद्धर्मत्वं न अश्नुवीत, भूतातिरिक्त तत्व उनका धर्म नहीं हो सकता, भूतों का धर्म नहीं हो सकता।
स्वात्मनि क्रिया विरोधात् स्वस्मिन् स्वस्मिन्नेव स्वविषयक क्रियायाः विरोधः भवति। यतो हि कः विरोधः कर्म कर्तृत्व विरोधः न हि अग्निर्ष्ण सन् स्वात्मानं दहति। ठीक है, अग्नि उष्ण होकर अपने आप को नहीं जलाती। नहीं नटः शिक्षितः सन् स्वस्कंधम अधिरोक्षति। नटः कथयपि शिक्षित्वा स्वस्य स्कंधे स्कंधम न आरोहति, स्वस्य स्कंधे आरूढ़ न भवति। नहीं भूत भौतिक धर्मेण सता चैतन्येन भूत भौतिकानि विषय क्रियण। यदि सत चैतन्य सता होने वाले भूत भौतिक का धर्म होने वाले चैतन्य के द्वारा भूत भौतिक विषयों को विषय नहीं किया जा सकता, उसका ही धर्म उसी कोई विषय नहीं करेगा। नई रूपादि भी स्वरूपम पर रूपम व विषय क्रियते ही। ये तो ही रूपादि भी धर्म ही स्वरूपम रूपम व खुद के रूप को अथवा दूसरे के रूप को विषय नहीं किया जाता। विषय क्रियन्ते तो बाह्य आध्यात्मिकानि भूत चैतन्य, परंतु चैतन्य के द्वारा बाह्य आध्यात्मिक भूत और भय भौतिक धर्मों को ही विषय किया जाता है। अतश्च यथा एव अस्यां भूत भौतिक विषयायाः उपलब्धेः भावो अभ्युपगम्यते एवं व्यतिरेको अपि अस्यास्ति। अस्याः तेभ्यः अभ्युपगन्तव्यः। अतः यथा एव अस्य भौतिक विषयायाः उपलब्धे, जैसे यथा येन प्रकारेण भूत भौतिक विषयानां उपलब्धे विषयाः भूत भौतिक विषयो यस्याः उपलब्धे स उपलब्धि भूत भौतिक विषया तस्याः भूत भौतिक विषयायाः उपलब्धे भावः अभ्युपगम्यते अस्तित्वं स्वीक्रियते। एवं इत्थमेव अस्याः तेभ्यः व्यतिरेक अभ्युपगन्तव्यः। तेभ्यः अर्थात् भूत भौतिक विषयेभ्यः पृथक्त्वं स्वीकर्तव्यम्। उपलब्धि स्वरूप एव च न आत्मा इति आत्मनो देह व्यतिरिक्तत्वम्। आत्मा उपलब्धि स्वरूपः एव नास्ति इति आत्मनः देहाद् व्यतिरिक्तत्वं भिन्नत्वं वर्तते। नित्यत्वं च उपलब्धे ऐक्यरूप्यात्। उपलब्धि नित्यत्वं किमर्थम? ऐक्यरूप्यात्, एक रूप होने से उपलब्धि नित्य है। अहम इदम अद्राक्षम इति च अवस्थान्तर योगे अपि उपलब्धत्वेन प्रत्यभिज्ञानात्। उपलब्धि नित्यत्वम, उपलब्धि नित्य है किमर्थम? ऐक्यरूप्यात्, एक रूप होने से। अहम इदम अद्राक्षम इति च अवस्थान्तर योगे, मैंने इसको देखा इस प्रकार अन्य अवस्थाओं का योग होने पर भी उपलब्धत्वेन प्रत्यभिज्ञानात्, उपलब्धि रूप से प्रत्यभिज्ञान होने से। स्मृत्याद्युपपत्तिश्च, स्मृति इत्यादियों का ज्ञान होने से। यथोक्तम शरीरे भावात् शरीर धर्म उपलब्धि थी। यद पूर्व पक्षी शरीर विद्यमानत्वात् उपलब्धि शरीरस्य धर्मः।
तद्वर्णितेन प्रकारेण तत्प्रतिपादितेन कथितेन प्रकारेण इति उक्तम्। अपि च सत्सु प्रतिपादिषु उपकरणेषु उपलब्धिर्भवति असत्सु न भवति। प्रतिपादिषु उपकरणेषु साधनेषु विद्यमानेषु शब्देषु सत्सु उपलब्धि अर्थात् ज्ञानं भवति असत्सु ज्ञानं न भवति। न च एतावता प्रतिपादि धर्म एव उपलब्धिर्भवति एतावता उपलब्धि प्रतिपादनेरानां धर्म एव अस्ति इति नास्ति एवं सति। देह देहे उपलब्धिर्भवति असति च न भवति इति न देहधर्मो न भवितुमर्हति देहधर्मो भवितुं न अर्हति। एवं सति देह उपलब्धिर्भवति असति च न भवति इति। इसलिए न देह धर्मो भवितुमर्हति देह का धर्म नहीं हो सकता उपलब्ध उपकरणत्व मात्रेणापि प्रतिपादिवत् देहोपयोगापत्तेः यथा प्रदीपे सति एव देह प्रकाश उपलब्धिर्भवति तद् वयं जानीमः किन्तु तत्र यथा तस्य प्रदीपस्य उपकरणमात्रं केवलं साधनमात्रं देह देह प्रदीपः तद्वत् देहः अपि साधनमात्रं न चात्यन्तं देहस्य उपलब्धौ उपयोगोऽपि दृश्यते। देहस्य उपलब्धौ अत्यंतम है ना उपलब्धौ देहस्य अत्यंतम उपयोगोऽपि न दृश्यते। उपलब्धि में ज्ञान में देह का अत्यंत उपयोग भी नहीं दिखता। निश्चिष्टे अपि यस्मिन् देहे स्वप्ने नानाविध उपलब्धि दर्शनात् अस्य स्थूलस्य देहस्य निश्चिष्टत्वेपि अर्थात् यदि अयं स्थूलः देहः स्थिरः स्यात् तदापि स्वप्ने अनेक प्रकारस्याः नानानुपलब्धेः दृश्यमानत्वात् एतस्य देहस्य तावत् उपयोगः नास्ति। तस्मात् अनवद्यम् अर्थात् दोषरहितं देह व्यतिरिक्तस्य आत्मनः अस्तित्वं देह भिन्नस्य आत्मनः अस्तित्वम् अस्ति इत्यत्र कश्चन दोषः न वर्तते इति सिद्धान्तेन स्वमतं संस्थापितम्। इतः अग्रे अंगावबद्धाध्यधिकरणस्य विचारम् आगत्य कुर्मः। ओम पूर्णमतः पूर्णमिदं